नमो नमः मित्राणि, भवतां सर्वेषां स्वागतं। वयं जानीमः संस्कृतभारत्याः सम्भाषणसन्देशपत्रिका नाम एका पत्रिका प्रकाशिता भवति सदैव प्रतिमासे। अस्मिन् मासे पत्रिकायां काः वार्ताः आगताः सन्ति तत्सर्वम् अस्मिन् चलच्चित्रे वयं ज्ञातुं शक्नुमः। अतः भवन्तः स्क्रिप्ट् न कृत्वा सम्पूर्णं पश्यन्तु, पुनः पठितुमपि शक्नुवन्ति। अतः विलम्बं न कृत्वा आगच्छन्तु। स्वागतम्। भाषणशिबिरम् मैसूरुनगरे सरस्वतीपुरे श्रीकृष्णधाम्नि एप्रिल् मासस्य 29तः मे मासस्य 11 दिनाङ्कपर्यन्तं सम्भाषणशिबिरं सञ्जातम्। शिबिरे 25 शिबिरार्थिनः आसन्। समारोपे विद्वान् आनन्दतीर्थ नागसम्पिगे निवृत्तनिदेशकः पूर्णप्रज्ञसंशोधनमन्दिरं मुख्यातिथिः आसीत्। कृष्णमित्रमण्डल्याः कृष्णधाम्नः च पदाधिकारिणः कार्यक्रमे भागम् अवहन्। नगरस्य सहसंयोजकः सुब्रह्मण्यः, बालकेन्द्रप्रमुखा सुरभिः, शिबिरशिक्षिका श्रीमती रमा, संस्कृताभिमानिनः च कार्यक्रमे उपस्थिताः आसन्। चेन्नैनगरे ग्रीष्मशिबिरम्। चेन्नैनगरे अडियार् प्रदेशे एप्रिल् मासस्य 27तः मे मासस्य 1 दिनाङ्कपर्यन्तं ग्रीष्मशिबिरम् आयोजितम्। 25 बालाः अत्र भागं गृहीतवन्तः। शिबिरे गीतानि, कथाः, क्रीडाः, भजनानि, भगवद्गीताश्लोकाः, सुभाषितानि च पाठितानि। कोङ्कणप्रान्तस्य प्रबोधनवर्गः। कोङ्कणप्रान्तेन मे मासस्य 18तः 24 पर्यन्तं लोढा वर्ल्ड् स्कूल् तळोजा इत्यत्र प्रबोधनवर्गः आयोजितः आसीत्। उद्घाटनसत्रे ज्येष्ठवित्तपत्रकारः वैभववझेवर्यः, गुरुदत्ततिरोडकरवर्यः च अतिथिरूपेण उपस्थितौ। चिन्मय आमशेखरः वक्तृरूपेण उपस्थितः आसीत्। 20 जनाः वर्गे उपस्थिताः आसन्। वरदा फड्के वर्गाधिकारिणी, किशोर उधोजी व्यवस्थाप्रमुखः, ख्याति देशपाण्डे शिक्षणप्रमुखः, मनीषा नायकदलाल कार्यवाहिका च आसन्। बौद्धिकसत्रेषु चिन्मय आमशेखरः, अखिलभारत सम्पर्कप्रमुखः श्रीशदेव पूजारी, प्रसाद उमर्ये च उद्बोधितवन्तः। समापने दर्शना सावन्तवर्या अतिथिरूपेण उपस्थिता आसीत्। नीरज दाण्डेकरः पाथेयभाषणेन मार्गदर्शनं कृतवान्। कोङ्कणप्रान्ते बालकेन्द्रप्रशिक्षणवर्गः। कोङ्कणप्रान्ते मे मासस्य 25-26 दिनाङ्कयोः तळोजा इत्यत्र बालकेन्द्रप्रशिक्षणं सम्पन्नम्। वर्गस्य उद्घाटनं सौ श्यामला भट्टा कृतवती। वर्गे बालकेन्द्रसञ्चालनोपयोगीनि विविधसत्राणि स्वीकृतानि। वर्गाधिकारिणी सौ वरदा फड्के, कार्यवाहिका सौ नेहा दाण्डेकर्, शिक्षणप्रमुखा सौ स्नेहल पाडळ्कर्, व्यवस्थाप्रमुखः श्री किशोर उधोजी, नियन्त्रिका सौ अनघा ताम्हनकर् च सञ्चालनसमित्यां कार्यं कृतवन्तः। प्रशिक्षणे 63 शिक्षार्थिनः प्रान्तस्य 18 जनपदतः आगत्य भागं स्वीकृतवन्तः। समापने पाथेयभाषणं श्री नीरज दाण्डेकरः कृतवान्। चेन्नैनगरे रटनाभ्यासकक्ष्या। चेन्नैनगरस्य अडियार् जनपदे लघुबालकानां शब्दसम्पत्तिवर्धनाय सङ्गणकद्वारा शब्दरटनाभ्यासपाठनम् आयोजितम्। मे मासस्य 2 दिनाङ्कतः 31 दिनाङ्कपर्यन्तं विभिन्नसमये 10 कार्यकर्त्र्यः पाठितवत्यः। 25 शब्दानां धातुद्वयस्य च रूपाणां कण्ठस्थीकरणं लक्ष्यम्। 300 बालैः उत्साहेन
प्रतिदिनम् अभ्यासः कृतः। पश्चिमक्षेत्रे प्रशिक्षणवर्गः। तळोजा प्रदेशे मे मासस्य 18 तः 30 पर्यन्तं पश्चिमक्षेत्रस्य प्रशिक्षणवर्गः आयोजितः आसीत्। वर्गस्य उद्घाटनसत्रे ज्येष्ठवित्तपत्रकारः वैभववजेवर्यः गुरुदत्ततिरोडकरवर्यः अतिथिरूपेण उपस्थितौ आस्ताम्। चिन्मय आमशेखरः वक्तृरूपेण उपस्थितः आसीत्। 12 दिनात्मके प्रशिक्षणवर्गे 27 स्थानेभ्यः 32 जनाः शिक्षार्थिरूपेण उपस्थिताः आसन्। प्रजिता देवारी महेश परळकरः वर्गाधिकारी कार्यवाहोत्तरदायित्वं निरूढवन्तौ। विक्रांत जोशी प्रशिक्षणप्रमुखः आसीत्। प्रणव बोगटे व्यवस्थाप्रमुखः आसीत्। बौद्धिकसत्रेषु अखिल भारत प्रचारप्रमुखः शिरीष भेडतगावकरः, अखिल भारत सम्पर्कप्रमुखः श्रीशदेव पुजारी, प्रसाद उमर्ये च उद्बोधितवन्तः। समापने बाबू सिंह राजपूतः, प्रकाश मोरे च अतिथिरूपेण उपस्थितौ आस्ताम्। कोङ्कण प्रान्ताध्यक्षा कल्पना आथल्येवर्या अध्यक्षभाषणं कृतवती। दीक्षान्त समारोहे शिरीष भेडतगावकरः पाथेयभाषणं कृतवान्। सोलापुरे सम्भाषणवर्गः। महाराष्ट्रे विवेकानन्द केन्द्रं संस्कृतभारत्याः सोलापुरशाखा इत्यनयोः संयुक्ताश्रये अभ्यासवर्गान्तर्गततया सम्भाषणवर्गः मे मासस्य 21 तः 31 पर्यन्तं सम्पन्नः। वर्गे 45 शिक्षार्थिनः सहभागिनः आसन्। अस्य समारोपे प्रमुखातिथित्वेन उपस्थितः आसीत् श्री अरविन्द जोशी। अतिथिपरिचयं हरीशः कृतवान्। शिक्षार्थिभिः नाटकं, संवादः, गीतं, परिचयः, मनोगतम् इत्यादयः प्रस्तुताः। प्रास्ताविकं निखिल बडवे कृतवान्। सूत्रसञ्चालनं शुभांगी कुलकर्णी कृतवती। धन्यवादं सुहास देशपाण्डे ज्ञापितवान्। एतं वर्गं शुभांगी, निखिल बडवे च चालितवन्तौ। व्रजप्रान्तस्य प्रबोधनवर्गः। आगरायां जून् मासस्य 5 दिनाङ्के व्रजप्रान्तस्य प्रबोधनवर्गः समुद्घाटितः। अस्मिन् अवसरे अध्यक्षीयोद्बोधनं कृतवती प्रान्ताध्यक्षा प्रा तुलसीदेवी। विशिष्टातिथिः आसीत् श्री हरिशंकर महोदयः। डॉक्टर धर्मेन्द्राग्रवालः प्रास्ताविकीं प्रस्तुतवान्। प्रांत प्रशिक्षण प्रमुखः सतीशः, व्रज प्रांत संघटन मंत्री श्री नरेंद्र भागीरथी, लक्ष्मीनारायणः, वर्गाधिकारी श्री रघुवीरः, ओम प्रकाश बहुसलः, हरस्वरूपः, डॉक्टर जगदीश शर्मा, गंगाधरारोड़ा च प्रमुखरूपेण उपस्थिताः आसन्। कार्यक्रमस्य सञ्चालनं डॉक्टर गौरव गौतमः कृतवान्। वर्गे 39 शिक्षार्थिनः उपस्थिताः। झिरियां मध्यक्षेत्रस्य प्रशिक्षणवर्गः। मध्यक्षेत्रस्य प्रशिक्षणवर्गः झिरियां सुसम्पन्नः। उद्घाटनसत्रे मुख्यातिथिरूपेण मत्स्यविभाग राज्यमन्त्री नारायणसिंह परमारः, विशिष्टातिथिरूपेण विधायकः अमरसिंह यादवः, विभागसङ्घचालकः उदयसिंह चौहानः, मुख्यवक्तृरूपेण क्षेत्रसंयोजकः भरतवैरागी, अध्यक्षरूपेण डॉक्टर लक्ष्मीनारायण पाण्डे च उपस्थिताः आसन्। वर्गस्य प्रतिवेदनं डॉक्टर जागेश्वर पटले उपस्थापितवान्। वर्गे 35 शिक्षार्थिनः उपस्थिताः आसन्। समापने शिक्षार्थिभिः कार्यक्रमस्य सञ्चालनं कृतम्। संस्कृत ग्राम नामकं नाटकं प्रस्तुतं च। कार्यक्रमे अस्मिन् मुख्याभ्यागतरूपेण गौतम टैटवालः, मुख्यवक्तृत्वेन डॉक्टर लक्ष्मीनारायण पाण्डेयः, अध्यक्षत्वेन डॉक्टर अशोककुमार भदौरिया, उदयसिंह चौहानः च उपस्थिताः आसन्। हिमाचलप्रदेशे उत्तरक्षेत्रस्य प्रशिक्षणवर्गः। हिमाचलप्रदेशस्य
पौण्टा साहिब इति स्थाने जून् मासस्य 8तः 20 पर्यन्तम् उत्तरक्षेत्रस्य प्रशिक्षणवर्गः प्रवृत्तः। अस्मिन् 112 शिक्षार्थिनः भागम् अवहन्। मुख्यातिथिरूपेण उपस्थितः आसीत् विभागसङ्घचालकः श्रीमान् चन्द्रशेखरः। विशिष्टातिथिरूपेण कैप्टन जगदीश सिंहाटवालः उपस्थितः आसीत्। मुख्यवक्तृरूपेण अखिल भारत सह प्रशिक्षण प्रमुखः डॉक्टर सचिन कठाळे मार्गदर्शनं कृतवान्। श्रीमान् कौशलकिशोरः वर्गस्य प्रास्ताविकम् उपस्थापितवान्। श्रीमता नवीनेन मञ्चसञ्चालनं कृतम्। धन्यवादज्ञापनं डॉक्टर मीनाक्षी मिश्रा अकरोत्। अस्मिन् अवसरे क्षेत्र संघटन मंत्री श्रीमान् नरेंद्र कुमारः, हिमाचल प्रांत सहमंत्री डॉक्टर ज्ञानेश्वरः, प्रशिक्षण प्रमुखः डॉक्टर मुकेशः, प्रचार प्रमुखः डॉक्टर सत्यदेवः, देहली प्रांत प्रशिक्षण प्रमुखः श्रीमान् आशुतोषः, प्रचार प्रमुखः डॉक्टर कृष्णमोहन पाण्डेयः, हरियाणा प्रान्तस्य प्रचार प्रमुखः श्रीमान् सत्येन्द्रः, जम्मू संघटन मंत्री ऋषिकुमारः, समाजस्य अन्ये गणमान्याः च उपस्थिताः आसन्। पुणे नगरे सम्भाषण शिबिरम्। पुणे नगरे MVG गृहसङ्कुले मे मासस्य 31तः जून् मासस्य 9 पर्यन्तं सम्भाषण शिबिरं प्रवृत्तम्। अस्य समापने शिक्षार्थिभिः सांस्कृतिककार्यक्रमाः प्रदर्शिताः। शिबिरं शुभदा रानडे, दिलीप रानडे च चालितवन्तौ। शिबिरार्थं सुचित्रा, यशोधन जोशी, श्रुति देशपाण्डे इत्यादयः सहकृतवन्तः। कार्यक्रमे अतिथिरूपेण पुष्कर कुलकर्णी, अध्यक्षरूपेण दिलीप करमरकरः च आगतौ आस्ताम्। सम्पन्नः प्रगतप्रशिक्षणवर्गः। संस्कृतभारत्याः प्रगतप्रशिक्षणवर्गः मे मासस्य 18 दिनाङ्कतः 30 दिनाङ्कपर्यन्तं बेङ्गलूरे अक्षरे सम्पन्नः। वर्गे अखिल भारत उत्तरदायित्ववन्तः, क्षेत्रीयोत्तरदायित्ववन्तः, प्रान्तस्तरीयाः मन्त्री संघटन मन्त्री प्रशिक्षण प्रमुखाः चेति 6 वर्गार्थिनः उपस्थिताः आसन्। वर्गस्य उद्घाटने अखिल भारत अध्यक्षः प्रा गोपबन्धुमिश्रः, उद्योजकः विजयसिंहः च उपस्थितौ आस्ताम्। सम्भाषण शिबिरस्य स्तरवर्धनं, कार्यकर्तृत्व विकासः चेति मुख्यम् उद्देशद्वयं निर्वहति। अस्मिन् वर्गे जी महाबलेश्वर भट्टवर्यः, संघस्य सह सरकार्यवाह श्री मुकुन्दवर्यः च उपस्थाय सत्रद्वये विशेषतया मार्गदर्शनं कृतवन्तौ। वर्गार्थिषु सत्रस्वीकरणं विहाय अन्य समये सर्वेपि शिक्षार्थी मनोभावेन सहभागं कृतवन्तः इति विशेषः। जनार्दन हेगडे, HR विश्वासः, सचिन कठाळे, रगसिंहराज पुरोहितः, दिवाकर शर्मा, सीताराम शर्मा, श्रीरामः, नंदकुमारः, वंदना भगिनी चेति शिक्षणगणे आसन्। जयप्रकाश गौतमः, श्रीशदेव पुजारी, सत्यनारायण भट्टः, शिरीष भेडत गांवकरः, दत्तात्रेय वज्रल्लिः, दिनेश कामतः इत्यादयः वर्गे मार्गदर्शनं कृतवन्तः। समापने पेजावर मठाधीशानां पूज्यानां श्री श्री विष्णुप्रसन्नतीर्थ स्वामिनाम् आशीर्वचनं सर्वैः लब्धम्। मुख्यातिथिरूपेण न्यायवादी SS नागानन्दवर्यः उपस्थितः आसीत्। पाथेय भाषणं तु दिनेश कामत महोदयस्य आसीत्। धन्यवादः। बालकेन्द्र प्रशिक्षणवर्गः दर्शनाय अग्रिमे इतोपि वयं जानीमः काः वार्ताः आगताः अद्य एतावत् पर्यन्तं केवलम्। नमो नमः, पुनः मिलामः।